ఈ పీజీ పాఠశాలాयै సర్వేభ్యः స్వాగతం. అహం రాష్ట్రీయ సంస్కృత సంస్థానస్య రాజీవ్ గాంధీ పరిసరే వ్యాకరణ విభాగే ఆచార్యः अस्मि. మమ నామ CSSN మూర్తి अस्ति. పరిభాషేందుశేఖరే వారణాదాంగం బలీయో భవతి ఇది పరిభాషాం ఆశ్రిత్య అద్య పాఠः ప్రచలతి. అత్ర ముఖ్యాంశాः ఇయాయ ఇయేష ఇత్యత్ర అనుపపత్తి ప్రదర్శనం, వారణాదాంగం బలీయః ఇది పరిభాషాయాः అర్థవివరణం, పరిభాషాయాः జ్ఞాపక ప్రదర్శనం, అత్ర ప్రాచీనానాం ఆశయవర్ణనం, గ్రంథకర్తుః ఆశయవర్ణనం ఇత్యేవమాద్యాः విచారాः అద్య అత్ర ప్రస్థూయంతే. పూర్వం అసిద్ధం బహిరంగమంతరంగే ఇది పరిభాషాయాः అపవాదభూతాः చతస్రः పరిభాషాः నిరూపితాः. తాः పరిభాషాः నాజానంతర్యే బహిష్వప్రక్లుప్తిః, అంతరంగానపి విధీన్ బహిరంగో లుగ్బాధతే, పూర్వోత్తరనిమిత్తక కార్యాత్ పూర్వం అంతరంగోపి ఏకాదేశో న, అంతరంగానపి విధీన్ బహిరంగో ల్యబ్బాధతే ఇతి. అస్మిన్నపి పాఠే అసిద్ధం బహిరంగమంతరంగే ఇది పరిభాషాయాः అపవాదభూతాయాः పరిభాషాయాः నిరూపణం క్రియతే. ఇయాయ ఇయేష ఇత్యత్ర దోషः అసిద్ధం బహిరంగమంతరంగే ఇది పరిభాషాయాः స్వీకారే ప్రాప్నోతి. ప్రథమతః ఇయాయ ఇతి రూపం కథం భవతి ఇది పరిశీలయామः. ఇణ్ గతౌ ఇది ధాతుः अस्ति. అయంచ ధాతుః ఆదాదికः अस्ति. అస్య ఏతి ఇది లట్ రూపం భవతి. ఇయాయ ఇది లిట్లకారే. ఇణ్ గతౌ ఇది ధాతోః కర్తరి లిట్. పరస్మైపదే తి ప్రత్యయే ఈ తి ఇది స్థితే పరస్మైపదానాం నళతు సుస్థలతు సణల్వమాః ఇచనేన తిపః నలాదేశే నల్ ఇత్యత్ర ఆ ఏవ శిష్యతే. ఈ ఆ ఇది స్థితే నలః నిత్వాత్ అచోయణితి ఇచ్చనేన ద్వితీయఖండస్య అచోయణితి ఇదానీం నల్ నలి ఈ ఆ ఇత్యవస్థాయాం లిటితాతోరణభ్యాసస్య ఇత్యనేన ధాతోః ద్విత్వే ఈ ఆ ఇది జాతే. ఇదానీం నలః నిత్వాత్ అచోయణితి ఇచ్చనేన ఉత్తరఖండస్య ధాతోః ద్విత్వే ఇకారస్య ఐకారే ఈ ఐ ఆ ఏచోయవాయావః ఇచ్చనేన అయాదేశే ఈ ఆయ్ ఆ అభ్యాసస్యాసవర్ణే ఇచ్చనేన అభ్యాస ఇవర్ణో వర్ణయోః ఇయంగోస్తః అసవర్ణే అచి ఇది కథనాత్ ప్రకృతే అసవర్ణ అచ్ ఆయ్ ఇత్యత్ర ఆకారः తస్మిన్ పరే అభ్యాసయవర్ణస్య ఇయంగాదేశే ఈయ్ ఆయ్ ఆ మేలనే ఇయాయ ఇది రూపం భవతి. ఏవమేవ ఇయేష ఇత్యత్ర ఇషు ధాతోః లిట్ ప్రథమ పురుష ఏకవచనే తిప్రత్యయే నలాదేశే లిటితాతోరణభ్యాసస్య ఇచ్చనేన ధాతోః ద్విత్వే ఇషు ఇషు ఆ హలాదిశేషే అభ్యాసస్య హలాదిశేషే ఈ ఇషు ఆ. ఇదానీం నలం నిమిత్తీకృత్య
नलः आर्धधातुकत्वेन पुगन्तलघुपदस्य च इच्छनेन उत्तरखण्ड इषु धातोः गुणे इ एषु आ इदानीम् अभ्यासस्यासवर्णे इच्छनेन असवर्णाच्परकत्वात् एकारपरकत्वात् अभ्यासस्य इयङादेशे इयु एषु आ मेलने इयेष इति रूपं भवति। एवं इये इयाय इयेष इति रूपयोः सिद्धिः भवति। इदानीं शङ्का, यदा इण्गतौ इति धातोः द्वित्वं कृतं तदानीम् इ ई आ इत्यस्ति। अस्याम् अवस्थायां इ ई अनयोः उभयोः अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। इकारस्य नलन्निमित्तीकृत्य, इकारः नाम धातुः, धातोः नलन्निमित्तीकृत्य अचो एणति इत्यनेन वृद्धिः प्राप्नोति। पूर्वं रूपनिष्पत्तिवेलायाम् अस्माभिः तत्र अचो एणति इत्यनेन वृद्धिः कृता। इदानीम् अत्र शङ्का, सवर्णदीर्घः भवति वा वृद्धिः भवति वा इति चेत् अत्र सवर्णदीर्घः अन्तरङ्गः भवति। यतोहि सवर्णदीर्घः इकार इकारयोः उभयोः क्रियते। वृद्धिस्तावत् बहिर्भूत नल् निमित्तकः अस्ति। अतः अन्तरङ्गत्वात् प्रथमं सवर्णदीर्घः प्राप्नोति असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया। सवर्णदीर्घे सति इ आ इति भवति। इदानीं कथञ्चित् अचो एणति इत्यनेन वृद्धिं कुर्मश्चेत् ऐ आ अनन्तरम् आयादेशे आय इति अनिष्टं रूपं प्राप्नोति। एवमेव येष इति रूपस्य विषयेपि इ इष् आ इत्यवस्थायाम् अस्माभिः सिद्धान्तरीत्या तत्र लघूपदगुणः कृतः, परन्तु अत्रापि सवर्णदीर्घः प्राप्नोति, लघूपदगुणः प्राप्नोति। तदानीं सवर्णदीर्घः अन्तरङ्गः भवति, लघूपदगुणः बहिर्भूत नल् निमित्तकत्वेन बहिरङ्गः भवति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गशास्त्रस्य प्रवृत्तौ ईश् आ इति भवति। तदानीं कथञ्चित् अनिष्टं रूपं प्राप्नोति। इयेषा इति रूपं न सिद्ध्यति, ईशा इति रूपं प्राप्नोति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः स्वीकारे इयाय इयेषा इति रूपयोः असिद्धिः भवति, रूपसिद्धिः न भवति इति शङ्का। तदर्थम् एषा परिभाषा आरब्धा, वारणादाङ्गं बलीयो भवति इति। वारणात् आङ्गं बलीयः भवति इति। वर्णस्य इदं वार्णम्, अङ्गस्य इदम् आङ्गम्। वर्णस्य इदम् इत्यर्थे तस्येदम् इत्यनेन अण् प्रत्ययः, एवमेव अङ्गस्य इदम् इत्यर्थे तस्येदम् इत्यनेन अण् प्रत्ययः। अत्र वर्णस्य इदम् इत्यत्र इदमर्थः निमित्तम् इत्यर्थः। अङ्गस्य इदम् इत्यत्र इदमर्थः उद्देश्यम्। एवञ्च वर्णनिमित्तकात् कार्यात् अंगोद्देश्यकं कार्यं बलवद्भवति इति परिभाषायाः अर्थः भवति। प्रकृते इयाय इयेषा इत्यत्र इ ई आ इत्यवस्थायां सवर्णदीर्घः अन्तरङ्गत्वात् प्राप्नोति। परं सवर्णदीर्घकार्यं कीदृशं कार्यम् इति परिशीलयामश्चेत्
सवर्णदीर्घं कार्यं वर्णनिमित्तकं कार्यं वृद्धिः अचोयणति इत्यनेन विधीयमाना वृद्धिः आङ्गं कार्यं भवति। अतः अनया परिभाषया सवर्णदीर्घापेक्षया आङ्गकार्यं वृद्धिः प्रवर्तते। वृद्धिः प्रवर्तते चेत् इकारस्य वृद्धिः ऐकारः भवति। इ ऐ आ इदानीम् आयादेशे इ आय् आ अभ्यासस्यासवर्णे इत्यनेन इयङादेशे इय आय् आ इयाय इति रूपं भवति। इयेषा इत्यत्र ये इष् आ इत्यवस्थायां सवर्णदीर्घकार्यम् आङ्गकार्यं भवति। वृद्धिकार्यं सवर्णदीर्घकार्यं वार्णकार्यं भवति। वृद्धिकार्यम् आङ्गकार्यं भवति। अतः अनया परिभाषया अङ्गकार्यस्य गुणस्य बलीयस्त्वबोधनात् गुणे इ एष आ इदानीम् असवर्णाच् परकत्वात् अभ्यासस्यासवर्णे इत्यनेन इयङि इयेषा इति रूपं सिद्ध्यति। एवं रीत्या अस्याः परिभाषायाः स्वीकारात् इयाय इयेषा इत्यादि रूपाणि सिद्ध्यन्ति। अस्याः परिभाषायाः ज्ञापकं किम् इति किञ्चित् परिशीलनीयम्। अस्याः परिभाषायाः ज्ञापकम् अभ्यासस्यासवर्णे इति इयङ् विधायकसूत्रस्थम् असवर्णग्रहणं ज्ञापकं भवति इति उच्यते। अभ्यासस्यासवर्णे इति सूत्रे असवर्णग्रहणं किमर्थं कृतम् इति चेत् असवर्णग्रहणं सवर्णे मा भूत्। सवर्णाचि सवर्णे अचि परे इयङ् मा भूत् इत्येतदर्थम् असवर्णग्रहणं कृतम्। यथा ईशतुः इत्यत्र ईषधातोरेव लिटि प्रथमपुरुषद्विवचने तस्प्रत्यये तस्य अतुसादेशे इष् अतुस् इति स्थिते इदानीं लिटिधातोरणभ्यासस्य इचरेण द्वित्वे इष् इष् अतुस् इति स्थिते अभ्यासकार्याणि हलादिशेषे इ इष् अतुस् इदानीं सवर्णदीर्घे ईशतुस् ईशतुः इति वस्तुतः रूपं भवति। तत्र इ इष् अतुस् इत्यवस्थायाम् अत्र अतुस् प्रत्ययः असंयोगाल् लिट् कित् इत्यनेन कित् भवति। असंयोगात् परः अपिल्लिट् कित् स्यात्, अयम् अपिल्लिट् भवति। अतः कित् भवति। कित्वात् किङिति च इति निषेधात् लघूपदगुणः न भवति। तदानीम् इ इष् अतुस् इत्यत्र अभ्यासस्यासवर्णे इति सूत्रे असवर्णग्रहणं नास्ति चेत् अत्र इदानीम् इयङादेशः प्राप्नोति। अत्र इयङादेशव्यावृत्त्यर्थं सूत्रे असवर्णग्रहणं कृतम्। इदानीम् असवर्णग्रहणमेव वस्तुतः नावश्यकं। कथमिति चेत् इ इष् अतुस् इत्यवस्थायाम् असवर्णग्रहणं नास्ति खलु। अतः इयङ् प्राप्नोति, सवर्णदीर्घ प्राप्नोति। तदानीम् अन्तरङ्गत्वात् सवर्णदीर्घः भवति। सवर्णदीर्घस्य अन्तरङ्गत्वम् अस्ति। इयङादेशस्य बहिरङ्गत्वम् एवं वक्तव्यम्। अभ्याससम्बन्धिनिमित्तकत्वात् अभ्यास इवर्णो वर्णयोः इयङोङौ भवतः इत्युच्यते। अभ्यासः नाम पूर्वोऽभ्यासः इत्यनेन अभ्यासः। पूर्वोऽभ्यासः इति द्वित्वं कथं भवति इति चेत् लिटि परे द्वित्वं भवति। तदानीमेव खलु पूर्वस्य अभ्याससंज्ञा। अतः एतत् परम्परया अवश्यं लिण्निमित्तकं बहिर्भूतलिण्निमित्तकत्वम् अस्ति। अतः इयङ् बहिरङ्गकार्यं भवति। अतः अन्तरङ्गत्वात् सवर्णदीर्घे सति तत्र इदानीम् इयङः प्राप्तिरेव नास्ति। इयङः प्राप्तेरेव अभावे तत्र इयङ् व्यावृत्त्यर्थं क्रियमाणं
असवर्णग्रहणं व्यर्थम्। एतद् असवर्णग्रहणं व्यर्थीभूय इमां परिभाषां ज्ञापयति। ज्ञापितायां तु किं भवति? अत्र वार्णादाङ्गं बलीयः इति बोधनात् वर्णनिमित्तक सवर्णदीर्घकार्यापेक्षया आङ्गं कार्यम् अत्र इयङादेशः, इयङादेशस्य बलवत्वात् इयङादेशः अत्र प्राप्नोति। इयङादेशे प्राप्ते इयङादेशव्यावृत्त्यर्थम् असवर्णग्रहणं स्वांसे चरितार्थम्। अत्र प्राचीनाः एवं वदन्ति, इ इषु अतुस् इत्यवस्थायाम् अन्तरङ्गत्वात् सवर्णदीर्घः प्राप्नोति, इयङः प्राप्तिरेव नास्ति, अतः असवर्णग्रहणं व्यर्थम् इति। इ इषु अतुस् इत्यवस्थायां सवर्णदीर्घ एव भवति, अतः तत्र इयङः प्राप्तेरेव अभावे असवर्णग्रहणं व्यर्थम् इति। अत्र सवर्णदीर्घ इयङोः अन्तरङ्गबहिरङ्गविचारः कर्तुम् अशक्यः इति तेषाम् आशयः। कथम् इति चेत् तेषाम् आशयो न अस्माकम् आशयः। कारणं सवर्णदीर्घः सर्वत्र भवति, इयङादेशस्तु अभ्यासस्य एव भवति। अभ्यासे इवर्णः भवति चेदेव उवर्णः भवति चेदेव इयङोङो भवतः, अतः अपवादत्वात् इयङ् भवति। यदि सर्वत्र अन्तरङ्गत्वात् सवर्णदीर्घ एव क्रियेत तदानीम् इयङ् शास्त्रं निरवकाशं भवति। अतः निरवकाशत्वात् सवर्णदीर्घं बाधते। अतः सवर्णे इयङ् प्राप्ते, सवर्णे इयङादेशः प्राप्नोति, प्राप्ते तद्वारणाय असवर्णग्रहणम् इति। अत्र एवमुच्यते, अस्य अपवादत्वं सवर्णदीर्घस्य अपवादत्वं इयङः वक्तुं न शक्यते इति ग्रन्थकारः वदति। तत्र कारणम् अपवादशास्त्रम् इति चेत् सर्वथा निरवकाशं भवति चेत्, परन्तु इयर्ति इत्यादि सकललक्ष्यप्राप्तयणपवादत्वस्यैव एरणाप्राप्तिन्यायेन अपवादत्वनिर्णयात् इति ग्रन्थकारस्य पङ्क्तिः अस्ति। अतः इयर्ति इत्यादि स्थलेषु सकललक्ष्येषु यत्र इयङादेशः विषये यणादेशः प्राप्नोति तादृशस्यैव इयङ् अपवादः इति वक्तव्यः। अतः अत्र अन्तरङ्गत्वात् अनवकाशत्वम् अपवादत्वात् इयङ् भवति इति वक्तुं न शक्यते इति। ग्रन्थकारः नागेशः एवं वदति, परे तु एतत् परिभाषाभावे अभ्यासस्येति सूत्रमेव व्यर्थम्। अस्याः परिभाषायाः अभावे अभ्यासस्य इति सूत्रमेव व्यर्थम् इति अभिप्रैति। तेषाम् आशयः एवं वर्तते, इदानीम् इण् धातोः यदा नल् प्रत्ययः कृतः, लिटि नल् प्रत्ययः कृतः, तदानीम् इ आ इत्यस्ति। इदानीम् अचो इणति इत्यनेन वृद्धिः भवति। वृद्धौ सति ऐ आ इति भवति। इदानीं द्विर्वचने ची इत्यनेन द्वित्वनिमित्ते अचिपरे अजादेशः स्थानिवद्रूपं लभते इति अर्थः स्वीक्रियते। यद्यपि द्विर्वचने ची इति सूत्रस्य अर्थः कौमुदी ग्रन्थे एवं नास्ति, परन्तु भाष्ये तत्र अनेन स्थानिवद्भावः उच्यते। तत्र स्थानिवद्रूपं लभते, स्थानिवत् कार्यं लभते इत्येवं रीत्या बहवः विचाराः तत्र कृताः। तत्र अन्ततः द्वित्वनिमित्ते अचिपरे अजादेशः स्थानिवद्रूपं लभते इति रूपादिदेशपक्षः सिद्धान्तितः।
अतः इदानीं यदा वृद्धिः कृता द्वित्वनिमित्ते अचिपरे लिटिपरे अजादेशः यः या वृद्धिः अत्र कृता तस्य स्थानिवद् रूपं लभते, वृद्धेः स्थानिवद् रूपं भवति। अतः इदानीं पुनः ई रूपं प्राप्नोति, ई आ। इदानीं द्वित्वे ई आ, इदानीं पुनः वृद्धिः प्राप्नोति, इदानीं पुनः अचयणति इत्यनेन वृद्धिः प्राप्नोति। तां वृद्धिं बाधित्वा सवर्णदीर्घे ई आ, वृद्धिं बाधित्वा सवर्णदीर्घे सति ई आ इत्यस्ति। इदानीम् अभ्यास एव नास्ति खलु, अभ्यासस्यैव अभावेन इयङः अत्र प्राप्तेरेव अभावेन अभ्यासस्य सवर्णे इति सूत्रं व्यर्थम्। एतत् सूत्रं व्यर्थीभूय इमां परिभाषां ज्ञापयति इति। ज्ञापितायां तु किं भवति, वारणादाङ्गं बलीयः इति कथनात् वर्णनिमित्तक सवर्णदीर्घापेक्षया आङ्गकार्यस्य अभ्यासस्य सवर्णे इत्यस्य बलवत्वबोधनात् अत्र सवर्णदीर्घः न भवति। सवर्णदीर्घ अभावे ई इत्यवस्थायाम् आङ्गकार्यं वृद्धिः भवति। तदानीम् ई ऐ आ, इदानीम् आयादेशे इयाया इति रूपं भवति इति अस्य सूत्रस्य स्वांसे चारितार्थ्यं वक्तुं शक्यते। इयर्ति इति सूत्रम्, इयर्ति इत्यत्र अस्य सूत्रस्य सार्थक्यम् अस्ति। रुधातुः जुहोत्यादिगणे अस्ति, तस्य लट् कर्तरि लट् प्रथमपुरुष एकवचने तिप्रत्यये कर्तरि शेपु इत्यनेन शेपु, तस्य जुहोत्यादिभ्यः श्लुः इत्यनेन श्लुः भवति। श्लुः नाम प्रत्ययस्य लुक् श्लु लुपः, अतः श्लु नाम प्रायः अदर्शनमेव। तर्हि जुहोत्यादिभ्यः श्लुः इत्यनेन श्लु अनन्तरं श्लौ इत्यनेन धातोः द्वित्वं भवति। द्वित्वे सति रु रु ति इति जाते इदानीम् अर्तिपिबर्त्योश्च इति सूत्रेण अत्र अभ्यास ऋकारस्य इकारः भवति। इकारे सति ईर् ति, इदानीम् अभ्यासे इकारः अस्ति, तस्य ऋकारः असवर्ण अच् परत्वेन अस्ति, अतः अभ्यासस्य सवर्णे इति सूत्रेण इयङादेशे ईय् ऋ ति। इदानीं तिप्रत्ययस्य सार्वधातुकत्वेन तं निमित्तीकृत्य ऋ इत्यस्य सार्वधातुकार्थातुकयोः इत्यनेन गुणे ईय् अर् ति मेलने इयर्ति इति रूपं भवति। अतः इयर्ति इत्यत्र इयङ् साधनार्थम् अभ्यासस्य सवर्णे इति सूत्रम् आवश्यकमेव। तर्हि एवं रीत्या सूत्रस्य सार्थक्य संभवे सूत्रस्य वैयर्थ्यम् उक्त्वा वारणादाङ्गं बलीयः इति परिभाषायाः ज्ञापकं भवति इति कथनं कथं युज्यते इति पूर्वपक्षिणाम् आशयः। तत्र ग्रन्थकारः एवं वदति, यदि केवलं इयर्तीति एकमेव लक्ष्यम् अस्य सूत्रस्य उदाहरणं भवति चेत् तर्हि उहु इत्येव वक्तुं शक्यते। उहु ऋशब्दस्य षष्ठी। उहु इत्यनेन ऋधातोः ग्रहणं कर्तव्यम् इति कथम् इति चेत् इणोयण् इति साहचर्याद्वा अथवा व्याख्यानाद्वा
अत्र रुधातोरेव ग्रहणम् इति निश्चेतुं शक्यते। अतः तदानीम् अभ्यासस्यासवर्णे इति व्यापकं सूत्रं नावश्यकम्, उः इत्येव सूत्रं पर्याप्तं भवति। नैकमुदाहरणं योगारम्भं प्रयोजयति इत्यपि तत्र तत्र शास्त्रे आगच्छति। व्यापकसूत्रस्य सार्थक्यप्रदर्शनं तथा न युक्तम् इति ग्रन्थकर्तुः आशयः। अथवा अभ्यासस्य अर्थौ अभ्यासस्य अर्थेः इति वा गुरुत्वात् नोक्तम्। अतः सूत्रं व्यर्थीभूय इमां परिभाषां ज्ञापयति इत्येव ग्रन्थकारस्य आशयः। अस्तु, इयर्तीत्येव एकमेव लक्ष्यमिति न, लक्ष्यान्तराण्यपि अस्माभिः प्रदर्श्यते। कथम् इति चेत् उच्यते, इदानीं ये शब्दः अस्ति तस्य ए इव आचरति इत्यर्थे आचारार्थे क्विप्रत्ययः क्रियते। क्विप्रत्यये सति आचारार्थे क्विपि सति ये इति इदानीं धातुः भवति। तस्य लिट् कर्तरि लिट् प्रथमपुरुष एकवचने तिप्रत्यये नलादेशे ये आ, इदानीं द्वित्वे ए आ, अभ्यास ह्रस्वे इ ए आ। इदानीम् अत्र अभ्यासे इकारः अस्ति, तस्य असवर्णाच् परत्वेन अस्ति। अतः सूत्रमत्र अभ्यासस्यासवर्णे इति सूत्रमत्र चरितार्थम्। एवमेव ऐ शब्दः, तस्मादपि आचारार्थे क्विप्, तत्रापि इदानीम् इ ऐ आ इति स्थिते असवर्णाच् परकत्वात् सूत्रसार्थक्यमस्ति। एवम् ओ शब्दः अस्ति, ओ शब्दस्यापि आचारार्थे क्विपि लिटि ओङर्थं सूत्रम् आवश्यकम्, उ ओ आ इत्यवस्थायाम्। एवमेव औ शब्दस्यापि आचारार्थे क्विपि लिटि उ औ आ इत्यवस्थायाम् असवर्णाच् परकत्वेन सूत्रं चरितार्थम्। एतादृशेषु स्थलेषु बहुषु स्थलेषु अभ्यासस्यासवर्णे इति सूत्रस्य चारितार्थ्यं वक्तुं शक्यते। तर्हि सूत्रस्य वैयर्थ्यम् उक्त्वा ज्ञापकत्वं कथं वक्तुं शक्यते। एवमेव ओणु धातुः अस्ति, ओण्डृ अपनयने तस्य नुलि ओण्णु नुल् अकादेशे ओणक इति भवति। ओणकमिव आचरति इत्यर्थे इच्छार्थे सुपात्मनः क्यच् इत्यनेन क्यच् प्रत्यये क्यजन्तात् सन् प्रत्यये उओणकीषति उ ओणकीषति इत्यत्र अभ्यासकार्याणि कृतानि, तदानीम् उ ओणकीषति इत्यत्र अभ्यासे उकारः अस्ति, तस्य असवर्णाच् परत्वेन अस्ति। अतः अत्र इयङ् साधनार्थम् इदं सूत्रं चरितार्थम्। एवं रीत्या बहुषु स्थलेषु सूत्रस्य चारितार्थ्यसम्भवे सूत्रस्य वैयर्थ्यम् उक्त्वा ज्ञापकत्वकथनं कथं सङ्गच्छते इति आक्षेपः। तस्य समाधानमुच्यते, दाश्वान् शाश्वान् मेढ्वांश्च इति सूत्रे भाष्ये भाष्यकारेण एवमुक्तम्, आचार्य प्रवृत्तिर्ज्ञापयति वारणादाङ्गं वलीयो भवति इति। यदयम् अभ्यासस्यासवर्णे इत्यसवर्णग्रहणं करोति इति भाष्यकारेण अभ्यासस्यासवर्णे इति सूत्रस्थ असवर्णग्रहणस्य वैयर्थ्यम् उक्त्वा परिभाषायाः ज्ञापकत्वं प्रतिपादितम्। यदि एतादृशाः प्रयोगाः सन्ति चेत् तर्हि असवर्णग्रहणस्य वैयर्थ्यम् उक्त्वा कथं परिभाषायाः ज्ञापकत्वं वदति। अतः अनेन भाष्येण ज्ञायते
एतादृशानां प्रयोगाणाम् अनभिधानमेव इति ग्रन्थकर्तुः आशयः। यतोहि भाष्यस्य तावत् प्रामाण्यमस्ति, भाष्यकारेण उक्तं चेत् तद् अवश्यं वैयाकरणैः पालनीयमेव इति वैयाकरणानां व्यवहारः अस्ति। अतः तादृशानां प्रयोगाणाम् अनभिधानमेव। अतः एतत् सूत्रं व्यर्थीभूय असवर्णग्रहणं व्यर्थीभूय परिभाषां ज्ञापयति इति। अत्र कश्चन विचारः कर्तव्यः। इदानीं भाष्यकारेण असवर्णग्रहणस्य ज्ञापकत्वम् उक्तम्। अत्रापि परिभाषायाः निरूपणावसरे प्रथमतः अभ्यासस्यासवर्णे इति सूत्रस्थम् असवर्णग्रहणम् अस्याः परिभाषायाः ज्ञापकम् इत्युक्तम्। तेषां मतं ग्रन्थकारेण खण्डयित्वा सम्पूर्णं सूत्रम् अस्याः परिभाषायाः ज्ञापकम् इत्युक्तम्। परं प्राचीनैः यदुक्तं तद् वस्तुतः भाष्यसम्मतमस्ति खलु। तर्हि तेषां मतं खण्डयित्वा भवान् इदानीं सम्पूर्णसूत्रस्य ज्ञापकत्वं वदति, एतत् भाष्यविरुद्धमप्यस्ति खलु इति चेत् अत्र ग्रन्थकारः एवं वदति, वस्तुतः इदानीं दाश्वान् शाश्वान् मीढ्वांश्च इति सूत्रभाष्यं परिशीलयामश्चेत् अत्र अभ्यासस्यासवर्णे इति सूत्रस्थ असवर्णग्रहणं व्यर्थीभूय इमां परिभाषां ज्ञापयति इति तावन्मात्रस्यैव ज्ञापकत्वं लभ्यते। इदञ्च भाष्यम् उपक्रमभाष्यमस्ति। तदनन्तरम् अन्ते उपसंहारभाष्यमस्ति। न ह्यन्तरेण गुणवृद्धि असवर्णपराभ्यासो भवति। उत्तरखण्डस्य गुणवृद्धि अन्तरेण असवर्णपराभ्यासः भवति इति उपसंहारग्रन्थेन असवर्णपराभ्यासः इति कथनात् अत्र इदानीं सम्पूर्णसूत्रस्य ज्ञापकत्वम् इति लभ्यते। इदानीम् उपक्रमभाष्ये असवर्णग्रहणस्यैव ज्ञापकत्वम् इत्युच्यते। उपसंहारभाष्ये सम्पूर्णसूत्रस्य ज्ञापकत्वम् इत्युच्यते। एवम् उपक्रमोपसंहारयोः विरोधः जातः। तदानीम् एकः न्यायः अस्ति, उपक्रमोपसंहारयोः विरोधे उपक्रमस्यैव प्राबल्यम् इति। अतः यदि उपक्रमोपसंहारयोः मध्ये विरोधः भवति चेत् तदानीम् उपक्रमस्यैव प्राबल्यम् इति न्यायेन उक्तं खलु। अतः उपक्रमभाष्यानुरोधेन असवर्णग्रहणस्यैव ज्ञापकत्वं वक्तव्यं खलु। तवैव भाष्यविरोधः अस्ति, ग्रन्थकर्तुरेव भाष्यविरोधः अस्ति, प्राचीनोक्तं तु युक्तमेव खलु इति चेत् उच्यते। उपक्रमोपसंहारयोः उपक्रमस्यैव प्राबल्यम् इति न्यायः शास्त्रे बहुत्र स्वीक्रियते, परन्तु अत्र तु न स्वीक्रियते। कारणं भवदुक्तं अयुक्तं भवति इत्याशयेन भवता अत्र न स्वीक्रियते वा इति आक्षेपोऽपि भवेदिति मत्वा तत्र ग्रन्थकारः एवं वदति, अनन्तरभाष्यविरोधात् अत्र उपसंहारस्यैव प्राबल्यम् इति। तत्र कारणम् अग्रे नैतदस्ति ज्ञापकम् अर्थ्यर्थमेतत् स्यात्। एतत् ज्ञापकं न भवति, अर्थ्यर्थमेतत् स्यात्। अर्थ्यर्थम् इयर्ति इत्येतदर्थम् एतत् भवति। एतद् भवति नाम कस्य? सम्पूर्णसूत्रस्य तत्र ज्ञापकत्वम् उक्तम्। इयर्ति चित्र इयं कृतं खलु। सम्पूर्णसूत्रस्य उदाहरणम् इयर्ति, अतः तदेव तत्र भाष्यकारः प्रदर्शितवान्। यदि
असवर्णग्रहणस्यैव वैयर्थ्यं भाष्यकारस्य आशयः स्यात् तदानीम् असवर्णग्रहणस्य एव उदाहरणानि प्रदर्शयति स्म। यथा ईशतुः ऊखतुः इत्यत्र असवर्ण उपक्रमोपसंहारयोः उपक्रमस्यैव प्राबल्यम् इति न्यायः नात्र स्वीक्रियते। तत्र कारणम् अग्रिमभाष्ये एवमस्ति, नैतदस्ति ज्ञापकम् अर्थ्यर्थमेतत् स्यात् इति। अतः सम्पूर्णसूत्रस्य यदुदाहरणमस्ति इयर्ति इति तदेव भाष्यकारेण तत्र प्रदर्शितं। यदि असवर्णग्रहणस्य वैयर्थ्यं चेत् तदानीम् असवर्णग्रहणस्य उदाहरणानि ईशतुः ऊखतुः इत्यादीनि भाष्यकारः प्रदर्शयेत्। अतः सम्पूर्णसूत्रस्य उदाहरणं भाष्यकारेण प्रदर्शितम्। अतः अत्र उपक्रमोपसंहारयोः मध्ये उपक्रमस्य प्राबल्यम् इति न्यायः भाष्यकारेण न स्वीकृतः। अतः मदुक्तरीत्या सम्पूर्णसूत्रस्यैव ज्ञापकत्वं भाष्यकारस्य अभिमतमस्ति। केवलम् असवर्णग्रहणस्य ज्ञापकत्वम् इति कथनं किञ्चित् चिन्तनीयमस्ति इति ग्रन्थकारः अभिप्रैति।